सर्वभूतेषु श्रद्धारूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः स्वाहा। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः स्वाहा। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः स्वाहा। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः स्वाहा। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः स्वाहा। या देवी सर्वभूतेषु पुष्टिरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः स्वाहा। या देवी सर्वभूतेषु क्षमारूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः स्वाहा। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः स्वाहा। रोगान् शेषान् पहंसि तुष्टारुष्टात् कामान् सकलान् अभीष्टान् त्वामाश्रितानां विपन्नराणां त्वामाश्रिताः श्रयता प्रयन्ति स्वाहा। ॐ सर्वाबाधाप्रशमनं त्रैलोक्यस्वाखिलेश्वरी एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनं स्वाहा। ॐ दुर्गे स्मृता हरिषभीतिमशेषजन्तो स्वस्ते स्मृता मतिमतीव शुभां ददासि। दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्थचित्ता स्वाहा। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे स्वाहा।